इस कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान। ह्रीं श्रीं क्लीं ऐं अरहं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमोरते भगवते श्रीमते पवित्र तल्यनुचति स्वाहा। तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि स जन्माप्ताञ्जनान् सर्वार्थ सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। सकल भुवननाथं तव जिनेन्द्रं सुरेन्द्रै रविष्टमाप्तं स्नातकं स्नाप्य यद्विश्वाराविन्द्र प्रदातु भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। ॐ ह्रीं रं सुगंधित वपु विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं स्वेदरहित विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं मलमूत्ररहित विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं हितमित वचन सहित विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं अतुल बल विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं श्वेत रक्त विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं अष्टाधिक सहस्र लक्षण विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं सम चतुः विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं वज्र विषम नारद सहनन विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं सुविक्षता विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं आकाश गमन विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं चतुर्मुख विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं दया दृष्टि विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं उपसर्ग रहित विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं कबलाहार रहित विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं संपूर्ण कला विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं नकेश वृद्धि रहित विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं अपलक दृष्टि विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं छाया रहित विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं सर्वभाषा विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं मैत्री भाव विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं दिशा निर्मलता विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं निर्मल आकाश विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं सर्व ऋतु फलित विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं निर्मल भूमि विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं स्वर्ण कमल विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं सुगंधित पवन विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं जयध्वनि विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं गंधोदक वृष्टि विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं कंटक भूरहित विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं पंच आश्चर्य विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं धर्म चक्र विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं अष्टमंगल विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं अशोक वृक्ष विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं सिंहासन विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं भामंडल विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं छत्रत्रय विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं चतुष्षष्टि चामर विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं पुष्प वृष्टि विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं दुन्दुभि विशेषणयुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलनिष्पामति स्वाहा। ॐ ह्रीं रं दिव्य ध्वनि विशेषणयुक्त श्री मुनिश्वित मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अनंत ज्ञान विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अनंत दर्शन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अनंत सुख विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अनंत बल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम अवधि ज्ञान बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम मने पर ज्ञान बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम केवल ज्ञान बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम बीज बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम कोष्ठ बुद्धि हृदयुक्त श्री मुनिश्वत ओम ह्रीं मरम सभिन्न ओम ह्रीं पदानुषाण बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम सभिन्न श्रोतत्व बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दूर स्वादित्य बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दूर स्पर्शत्व बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दूर घ्राणत्व बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दूरदर्शित्व बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दूर श्रवणत्व बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दरम चतुर्दश पूर्वित्व बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अष्टांग महानिमित्त बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम प्रज्ञा श्रवणत्व बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम प्रत्येक बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम बाधित्व बुद्धि हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अणिमा विक्रियानिध्यक्ष श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं महिमा विक्रियानिध्यक्ष श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं लघिमा विक्रियानिध्यक्ष श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं गरिमा विक्रियानिध्यक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम प्राप्ति विक्रियानिध्यक्ष श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम पराक्रम विक्रियानिध्यक्ष श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम ईसत्व विक्रियानिध्यक्ष श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम भाषित्य विक्रियानिध्यक्ष श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अप्रतिघात विक्रियानिध्यक्ष श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अंतर्ध्यान विक्रियानिध्यक्ष श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं कामरूप विक्रियानिध्यक्ष श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं नवस्थलगामी चारणिध्यक्ष श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम जल चारण क्रियानिध्यक्ष श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं जंघा चारणिध्यक्ष श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम फल पुष्पत्र चारण क्रियानिध्यक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम अग्निधूम चारण क्रियानिध्यक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम मेघधारा चारण क्रियानिध्यक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम तंतु चारण क्रियानिध्यक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम ज्योतिष चारण क्रियानिध्यक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम मरुच्चारण क्रियानिध्यक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम उग्र तप हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दीप्त तप हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम तप्त तप हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम महातप हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम घोर तप हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं घोर पराक्रम तप हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं अघोर ब्रह्मचर्य तप हृदयुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम मन वचन काय त्रियुग बलुद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम अमूर्ष औषधियुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम छल औषधियुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम जल औषधियुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम मल्ल औषधियुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम विप्रुष औषधियुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम सर्व औषधियुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम मुख निर्विसृद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं मरम दृष्टि निर्विसृद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शुभंति स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं बं बं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमरते भगवते श्रीमते। ओम ह्रीं क्रों मम पापम खंडय खंडय जय जय दय दय पच पच पाचय पाचय। ओम नमो अरहम झम झीम छीम हम शा झम वम ह्रा या शा छाम छीम छूम छे छै छौम छोम छम छा छीम ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमरते भगवते श्रीमते ठाठ। अस्माकं भारत वर्ष में जितने आचार्य मुनि आर्यका छुल्लक छुल्लिका संघ हैं, समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्य सिद्धार्थम सर्वमार्थम श्रीमद् भगवत अर्ह सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान राजेश कुमार जी जैन स्वास्थ्य लाभ की बहुत बहुत मंगलमय शुभकामना। श्रीमती मोना जी जैन, श्रीमान रोमिल जी, श्रीमती अनुश्री जी, अरहम जी, रिद्धिका जैन, समस्त परिवार बीना निवासना, रुचिरा जैन, वैभव जैन, कबीर जी पाटनी निवास समस्त परिवार शुभकामना। श्रेष्ठ श्रीमती सरोजबाई सिंघई स्वास्थ्य लाभार्थम मंगलमय शुभकामना। विनोद जैन जन्मदिन की बहुत बहुत मंगलमय, विनोद जी के जन्मदिन की मंगल शुभकामना। विनोद मीना के विवाह वर्षगांठ की भी मंगलमय शुभकामना। पुणे निवासना श्रीमान प्रभाचंद जी, श्रीमती चंद्रकला जी जैन, रवि जी, नीलम जी, विवेक जी, रचना जी, आदित्य जी, सम्यक जी, नयन जी, बाकलीवाल परिवार भीलवाड़ा निवासना पूरे परिवार शुभकामना। श्री श्री चक्रेश कुमार जी, श्रीमती स्मिता जी, डॉक्टर अर्थक जी, डॉक्टर आर्यन जी जैन विदिशा परिवार के लिए शुभकामना। श्रेष्ठी जिनेन्द्र जी, प्रेमलता जी, स्वास्थ्यावर्तम रश्मि जी, पलाश जी, ऋषभ जी, आशीष जी, स्मिता जी, सिमरन जी, मेरठ निवासा पलाश ऋषभ के करियर के लिए मंगलमय शुभकामना। विनोद जी, श्रीमती मधु जी, अमित जी, जागृति जी, प्रशांत जी, प्राप्ति जी, आद्या जी, आरबी जी, श्रीमाल जैन व्यापार परिवार के लिए बहुत बहुत मंगलमय शुभकामना। प्रकाश चंद जी जैन आरोग्यार्थम शीघ्र स्वागतम, प्रकाश चंद जी के लिए बहुत बहुत मंगल शुभकामना। श्रीमती पृथ्वा जी जैन देवरी निवासना पूरे परिवार के लिए मंगल शुभकामना। अक्षत जैन बेंगलुरु आरोग्यार्थम शीघ्र स्वागतम, अक्षत के लिए मंगलमय शुभकामना। सुलोचना सेठी, पुखराज सेठी, एकता सौरभ समस्त परिवार भीलवाड़ा निवासना। मंजू जी के जन्मदिन की बहुत बहुत शुभकामना। अभिलाषा जी, अखिल जी जैन समस्त परिवार दिल्ली निवासना। कमल कुमार जी जैन, गुणमाला जी, योगेंद्र जी, वैभव जी जैन समस्त परिवार दिल्ली निवासना। श्री शांति भट्टारक पाद प्रसादा सद्धर्म श्री बलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म स्वस्य परस्वर्ग प्रसन्तुनः। ओम वृषभद श्री वर्धमान पर्यंता चतुर्विंशति अरंत भगवंता सर्वज्ञ परमंगल नाम दया समस्त शांत्यारा परिवारी मित्र च सिद्धिं तन्वन्तु सद्धर्म कर्षमत च सिद्धिं प्रच्छन्तुनः। ओम नमृते भगवते श्रीमते श्रीमत् वासितंकराय श्रीमद रत्नतुरूपाय दिव्य तेजमूर्तये प्रभा मंडल मंडिताय द्वादश गण सत्यानंद चतुष्टय सहिताय समोसरण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश दोष रहिताय षट्चत्वारि गुण संयुक्ताय परमेष्टि परम पवित्राय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोक मही व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत ज्ञान दर्शन भी सुखदाय त्रिलोक वसंकराय सत्य ज्ञानाय शब्रह्मण व्रत फला मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर संगोप सर्ग विनाशनाय घाति कर्म शंकराय अजरास्माकम श्रावक श्रेष्ठ श्रीमान राजेश जी जैन स्वास्थ्य लाभ की बहुत बहुत मंगलमय, राजेश जी के स्वास्थ्य लाभ की मंगलमय शुभकामना। श्रीमती महाराज जी की शुभकामना। श्रीमान रोमिल जी, श्रीमती अनुश्री जी, अरहम जी, रिद्धिका जैन बीना परिवार के लिए मंगलमय शुभकामना। रुचिराज वैभव कबीर जी पाटनी परिवार के लिए मंगल शुभकामना। श्रीमती सरोज सिंह स्वास्थ्य लाभ की बहुत बहुत शुभकामना। विनोद जी को जन्मदिन की शुभकामना। विनोद मीना जी के विवाह वर्षगांठ की भी मंगलमय शुभकामना। पुणे निवासना पूरे परिवार सुख शांति समृद्धि आरोग्यता की मंगल। श्रेष्ठ श्रीमान प्रभाचंद जी, श्रीमती चंद्रकला जी, रवि जी, नीलम जी, विवेक जी, रचना जी, आदित्य जी, सम्यक जी, नयन जी, बाकलीवाल परिवार भीलवाड़ा के लिए मंगलमय शुभकामना। श्रेष्ठी चक्रेश जी, श्रीमती स्मिता जी, डॉक्टर अर्थ जी, इंजीनियर आर्यन जी, विदिशा परिवार के लिए मंगल शुभकामना। श्रेष्ठ जनेन्द्र जी, प्रेमलता जी, आरोग्यार्थम स्वास्थ्यार्थम श्रीमती रश्मि जी, पलाश ऋषभ के कैरियर के लिए मंगलमय शुभकामना। आशीष जी जैन, स्मिता स्वास्थ्यार्थम सिमरन जैन, मेरठ निवासना। विनोद जी, श्रीमती मधु जी, अमित जी, जागृत जी, प्रशांत जी, प्राप्ति जी, आद्या जी, आरबी जी, श्रीमाल जैन ब्यावर परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठी कमलेश जी, श्रीमती सीमा जी, शुभम जी, इसका जी, तन्मय जी, नमई मुंबई परिवार शुभकामना। श्रेष्ठ श्रीमान प्रकाश संजी जैन आरोग्यार्थम शीघ्र स्वागत, प्रकाश संजी के साथ लाभ की मंगलमय शुभकामना। देवरी निवासना श्रीमती पृथ्वा जी, दोनों के लिए बहुत बहुत शुभकामना। अक्षत जैन बेंगलुरु आरोग्यार्थम शीघ्र स्वागतार्थम समस्त प्रकार की विघ्न बाधा निवारणार्थम शीला जी, विनोद जी के लिए भी मंगलमय शुभकामना। सुलोचना सिटी, पुखराज सिटी, एकता सौरभ समस्त परिवार भीलवाड़ा, मंजू जी के जन्मदिन की शुभकामना। विलासा जी, अखिल जी समस्त परिवार अशोक बिहार दिल्ली की शुभकामना। कमल कुमार जी, गुणमाला जी, योगेंद्र जी, वैभव जी समस्त परिवार दिल्ली के लिए मंगल। समस्त तीर्थरक्षक, समस्त गौरक्षक, समस्त विधानकर्ता, समस्त मंदिर निर्माणता, समस्त गौशाला निर्माण के लिए मंगलमय शुभकामना। जिनका जन्मदिन उनके लिए शुभकामना, जिनकी विवाह वर्षगांठ उनके लिए शुभकामना। किसी परिवार के रोगी या दुखी या किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य की मंगल कामना। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शांति समस्त परिवार के लिए बहुत बहुत मंगल कामना। व्याधिम घिनंतो, व्याधिम घिनंतो, व्याधिं घ्नन्तु। श्री जनवेशु अस्माकं सेवकानां सर्वदोष रोग शोक भय पीड़ा विनाशनं भवतु। ओम नमरते भगवते प्रक्षिणा सिद्ध दिव्य तेजमूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न प्रनाशनाय सर्वगपत विनाशनाय सर्पर्क छत्र विनाशनाय सर्वरिष्ट शांतिकराय। ओम राम ह्रीं ह्रूं रमुरास्य नमः। मम सर्वविघ्न शांतिं कुरु कुरु मस तुष्टिं कुरु कुरु मस पुष्टिं कुरु कुरु स्वाहा। मम कामं रति कामं वलि कामं क्रोधं पापं वैरं च अग्निबाह्य भयं सर्व शत्रु विघ्नं सर्वोपसर्गं सर्वविघ्नं सर्वराजभयं सर्वदुष्टभयं सर्वसिंहादिभयं ग्रहभयं सर्वदोष व्याधिं डामरं च सर्वपरमन्त्रं सर्वात्मघातं परघातं च सर्वसूल रोगं कुक्षिरोगं अक्षिरोगं शिरोरोगं जररोगं हृदयरोगं मधुरोगं कनरोगं फंगस रोगं कैंसर रोगं लंपी रोगं समस्त रोगं च नरमारे सर्वगजस्सुगो महिष्मारे सर्वासधान विसुदुगुल पत्र पुष्प फलमारे सर्वाष्टमारे सर्वकुरूर वैताल साकनी डाकनी भयानी सर्वेदनीयम सर्वमोहनीयम सर्वासमारे। अस्माकं श्रावक श्रेष्ठ श्रीमान राजेश कुमार जी जैन स्वास्थ्य लाभ की बहुत बहुत मंगलमय शुभकामना। श्रीमती मोहना जी के लिए शुभकामना। श्रीमान रोमिल जी, श्रीमती अनुश्री जी, अरहम जी, रिद्धिका जैन, बीना परिवार के लिए शुभकामना। रुचिरा जैन, वैभव जैन, कबीर जैन, पाटनी परिवार के लिए मंगल शुभकामना। श्रीमती सरोज जी सिंह आरोग्य स्वास्थ्य लाभ की मंगल कामना। विनोद जी को जन्मदिन की शुभकामना। विवाह वर्षगांठ विनोद मीना की विवाह वर्षगांठ की भी बहुत बहुत मंगला पुणे निवासना। श्रीमान चक्रेश कुमार जी, श्रीमती स्मिता जी, डॉक्टर अर्थक जी, इंजीनियर आरएन जी, विदिशा परिवार की शुभकामना। श्रेष्ठी श्रीमान जिनेन्द्र जी, प्रेमलता स्वास्थ्य रश्मि जी, पलाजी मेरठ, ऋषभ जी मेरठ निवासना परिवार शुभकामना। पलाश ऋषभ के कैरियर की शुभकामना। आशीष जी जैन, स्मिता सिमरन के लिए शुभकामना। विनोद जी, श्रीमती मधु जी, अमित जी, जागृत जी, प्रशांत जी, प्राप्ति जी, आद्या जी, आरवी जी, श्रीमाल जैन व्यापार परिवार के लिए मंगलमय शुभकामना। श्रेष्ठी कमलेश जी, श्रीमती सीमा जी, सुमन जी, इसका जी, तन्मय जी, नमी मुंबई परिवार शुभकामना। प्रकाश चंद जी जैन आरोग्यार्थम शीघ्र स्वास्थ्यार्थम समस्त प्रकार की विघ्न बाधा निवारणार्थम श्रीमती प्रतिभा जी देवरी परिवार के लिए बहुत बहुत शुभकामना। अक्षय जैन बेंगलुरु आरोग्यार्थम शीघ्र स्वास्थ्य समस्त प्रकार की विघ्न बाधा निवारणार्थम श्रीमान विनोद जी, श्रीमती शीला जी जैन मुजफ्फरनगर परिवार के लिए भी शुभकामना। सुलोचना सेठी, पुखराज सेठी, एकता सौरभ समस्त परिवार भीलवाड़ा के लिए शुभकामना। मंजू जी की जन्मदिन शुभकामना। बिलासा जी, अखिल जी जैन समस्त परिवार अशोक विहार दिल्ली निवास। कमल कुमार जी, गुणमाला जी, योगेंद्र जी, वैभव जी दिल्ली परिवार के लिए शुभकामना। अशुभ करजन दुखानी, अशुभ करजन दुखानी, अशुभ करजन दुखानी, दुष्धन कतान मंत्र तंत्र दृष्टि मिष्टि छल छिद्र दोषान सर्व दुष्ट देव दानव वीर नन्हा सिंह निकर दोषान सर अष्टकुली नाग जनित विषयानि स्थावर जंगम वृश्चिक सर्पादि कर दोषान श्रीहस्पति के दोषान पर शत्रुमाटन विद्वेषन मोहन वसकर्ण दोषान ओम ह्रीं सभ्य सिद्ध दिगंबर जन ज्ञानोदय चित्नारी लस्य प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्वाण गण सन संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौर्य शांति पूरा पूरा सर जीवानंद सर जनानंद सर भव्यानंद सर गोकुलानंद सर राजानंद सर ग्राम नगर खेट करवट मट्ट पत्तण सम्मानंद सर्वानंदनम कुरु स्वाहा। यत् सुखम त्रिश्लोकेषु व्याधि वृषं वर्जितम अभ्यक्षरुगे सस्रेस्तु विधेयते। श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यम आरोग्यमस्तु समस्त शांति परिवार मंगल तुष्टिरस्तु सिद्धिं वृद्धिं समृद्धि प्रदे प्रतापम कांतिम शांति समाधि वृतता जगत्माम उत्तमाम शांतिधारा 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 संपूजकानां प्रतिपालकनमितेन्द्र समान तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञ करोतु शांति भगवत जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान।